त्रयोविंशः सर्गः इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः संदिश्य च ततः सर्वा राक्षसीर्निर्जगामः निष्क्रान्ते राक्षसीन्द्रे तु पुनरन्तःपुरं गते राक्षस्यो भीमरूपास्ताः सीतां समभिदुद्रुवुः ततः सीतामुपागम्य राक्षस्यः क्रोधमूर्च्छिताः परं परुषया वाचा वैदेहीमिदमब्रुवन् पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्यात्वं सीते न बहुमन्यसे ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधतां राक्षी सीतां करतलोदरीं प्रजापतीनां षण्णां तु चतुर्थो यः प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसः सुतः नाम्ना सविश्रवा नाम प्रजापतिसमप्रभः तस्य पुत्रो विशालाक्षी रावणः शत्रुरावणः तस्य त्वं राक्षसीन्द्रस्य भार्या भवितुमर्हसि मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत् विवर्त्य नयनीकोपान्मार्जारसदृशे क्षणा येन देवास्त्रयस्त्रिंशद्देवराजश्च निर्जिताः तस्य त्वं राक्षसीन्द्रस्य भार्या भवितुमर्हसि ततस्तु प्रघसा नाम राक्षसी क्रोधमूर्च्छिता भर्त्सयन्ती तदा घोरमिदं वचनमब्रवीत् वीर्योत्सिक्तस्य शूरस्य सङ्ग्रामेषु निवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लप्स्यसे प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागां त्वामुपैष्यति रावणः समृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं समुत्सृज्य त्वामुपैष्यति रावणः अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत् असकृद्देवतायुद्धे नागगन्धर्वदानवाः निर्जिताः समरे येन सते पार्श्वमुपागतः तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमद्य राक्षसीन्द्रस्य भार्या त्वन्नेच्छसे धमे ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत् यस्य सूर्यो न तपति भीतो यस्य च मारुतः न वाति स्मायतापाङ्गे किं त्वं तस्य न तिष्ठसि पुष्पवृष्टिं च तरवो
मुमुचुर्यस्य वै भयात् शैलाश्च सुभ्रुपानीयं जलदाश्च यदेच्छति तस्य नैरृतराजस्य राजराजस्य भामिनी किं त्वं न कुरुषे बुद्धिं भार्यार्थे रावणस्य हि साधुते तत्वतो देवी कथितं साधु भामिनी गृहाण सुस्मिते वाक्यमन्यथा न भविष्यसि इत्यार्षे श्रीमद् रामायणे सुंदरकांडे त्रयोविंशः सर्गः।